्रह्म गुरुर्विष्णुः गुरुर्देवो महेश्वराः गुरुर्साक्षात् परब्रह्मा तस्मै श्रीगुरवे नमः गुरुगणेशप्रार्थनं समर्पयामि आगमासन्तु देवानां गमनाकं तु रक्षतां गुरुघण्टां तत्र देवतावानला अवक्रमंत विकेशा रोदेना सामेत पृथ्वीत्वया लोका दिवी ष्णुना चाराया दें कुसनम विष्णुशक्ति सोपे शंकवर्णे मही अने संयुक्त भूमिदेव नमस्ते प्रातनम समर्पया प्रणवस्थ्रह्मषि पर गायत्री ओम अ वोजो धीर सोमृ तं ब्रह्म गुरव वस्वरो ममो <coughs> पाता समस्त अदृ तक्षे श्री परमेश्वरा प्रित्यत्तम शुभभ्याम सुवेशोभाने मुहूर्ते आद्य ब्रह्मणां जिया परारदेश्वेटा वरहल्पे विवस्वता मन्मन्तरे कलियुगे के प्रथम पादे जम्बू द्वीपे भारतवर्षे व्रत खंड गोदावरिया दक्षिण तीर शालीशक बहुद्धावतरे श्रीराम क्षेत्र अस्तमे व्यवहारिके चंद्रमा प्रभावादि संवस्करण मध्य श्री क्रोधीनामा संवस्करे दक्षिणायने शरद अश्वाशासे शुक्लपक्षे चतुर्थ्याम पंचम्यांशुत बिंदुवासायां अनुराधानक्षत्र संयुक्तायाीति संयुक्तायालकर्ण संयुक्ताया शुपनक्षत्रा, शुपयोगा, शुत परनायंगुणा, विजे जेणा विजश्तायाम, जे सुभाधि वम उबत्ता, समस्ता दुरतक्षेत्वार, श्रीपनमिष्वरा, प्रिथ्यनतम्मा, स्यमजमान, स्यमान्न्याह, ಕಲಶಾರದನಂತ ಗರಿಷ್ಠೇ ಕಲಶಂ ಜಂದಾಕ್ಷರಪತ್ರ ಪುಷ್ಪೈರಭ್ಯಚ ಕಲಶಂ ಪ್ರಶ್ವಾ ಓಂ ಕಲಶಸ್ಯ ಮುಖೇ ವಿಷ್ಣು ದಂತೆ ರುದ್ರಸ್ಮಾವಶಿತಾಃ ಮೂಲೇ ತತ್ರ ಸ್ಥಿತೋ ಬ್ರಹ್ಮಾವಕ್ಯೇ ವನ್ನಣ ಸ್ವರಾಃ ಕ್ಷೋಬ್ಧ ಸಾಗರ ಸರ್ವೇ ತತ್

ओम अभोय गन्धम विश्वो नय पहा प्राघावा पहा दिना पूना ओम गना न भडा दलि अडा दगा धादि नगमधा वजिगस्य भयदिगस्य वरत्यमा सर्वले वता आ भगव भगव स्त्रक ओम इममे गंगे यमुने तरस्वते जतस्त्रिया स्तोपम जदा परस्निया सिज्ञिया वद्रते विदस्तया जेकेय श्रद्ध्या सोमया वस्मित कवगंतादि सर्व आवापयामि तापयामि पूजयामि अदशोद जैन पूजा वृत्यानी समप्रोप्य देवम सम्प्रोप्य आत्मनंच सम्प्रोप्य देशम जलम सिदाय अदशा पूजा समत्पयामि देवो देवालय अप्रक्तो जीवो देव सनातनः तदेव ज्ञान धर्माल्यं सोहं भावेन पूजयेत ओम आत्माये नमः अंतरात्मने नमः ज्ञानआत्मने नमः परमात्मने नमः आत्मपूजा

जातवेदसे सुनवासो मा यतो निदः तिवेदः स न परिषदति दुर्गाणि विश्वा नामे प्रसिन्तुम् दुरिता विग्निः तामग्निवर्णाम् तपसा ज्वलन्ते वै लोचने कर्म परिदृष्टा दुर्गाम् देवी गुम् शरणमहम् प्रपद्ये सुतरसितरते नमःपदे నవ నవమయోే సహస్రాక్షర పరమే వన్న మామేశ్వర్య నమ్యామి సమర్పయా ఆవాహయా రత్నాసింహాసనం సమర్పయా పాదయో పాద్యం పాద్యం సమర్పయాం సమర్పయామి ముఖే ఆచమనం ఆచమనం సమర్పయాపయాపోర योगश्चिवतमोदारद्यवायदेहनः कुचतेरिव मातरः तत्स्मारम् गमवा वरणं समर्पयामि पुष्पवालिकं समर्पयामि दन्तद्वारा दरादर्शामित्यभिष्टां भरेणि ईश्वरेकम सर्वोदानं ताभिहृतयस्यं इवन्दतां धारयामि दारयामि चूर्णं समर्पयामि उक्कुमार समर्पयामि अक्षतान् समर्पयामि पुष्पाणि च समर्पयामि विश्वस्ता दुर्लक्ष्यद्वारा श्री परमेश्वरा जमानस्य श्री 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 नरेन्द्रदामोददास्मोदी नाम अमितशाह नाम योगी आदित्यनाथजी नामस्य श्री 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 हिलकृष्णशास्त्रीजी नाम देस्य खण्डा हिन्दुसाम्राज्यस्थापनस्य खण्डा हिन्दुपरम्परस्य सर्वासनातनपरम्परस्य सर्वजीवराशिवर्गस्य सर्वलोकाजनस्य सर्वा भक्ताजनस्य ಶ್ರೀ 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 ಮಹಾಲಕ್ಷ್ಮಿ ಮಹಾ ಸರಸ್ವತಿ ಮಹಾಕಾಳಿ ಸಂಪೂರ್ಣ ಅನುಗ್ರಹ್ವಾರಂಗ ಶ್ರೀ ಪಾರ್ವತಿ ಪರಮೇಶ್ವರಿ ಭಕ್ತಿಯಿಂದ ಅಮ್ಮನವರಲ್ಲಿ ಪ್ರಾರ್ಥನೆ ಮಾಡಿಕೊಳ್ಳಿ ಶ್ರೀ ವಿಶೇಷವಾಗಿ ನವರಾತ್ರಿಯ ಪರ್ವಕಾಲದಲ್ಲಿ ಅಮ್ಮನವರಿಗೆ ವಿಶೇಷವಾಗಿ ಅಲಂಕಾರ ಸೇವೆ ನಡೀತಾ ಇದೆ ಸಾಮೂಹಿಕ ಕುಂಕುಮಾರ್ಚನೆ ಎಲ್ಲರೂ ಭಕ್ತಿಯಿಂದ ಮನವರಲ್ಲಿ ಪ್ರಾರ್ಥನೆ ಮಾಡಿಕೊಳ್ಳಿ ನಮಗೆಲ್ಲರಿಗೂ ಶ್ರೀ ಜಗನ್ಮಾತೆಯು ಸಂಪೂರ್ಣ ಆಯುರಾರೋಗ್ಯ ಸುಖ ಶಾಂತಿ ನೆಮ್ಮದಿಯನ್ನು ಅನುಗ್ರಹಿಸಿ ನಮ್ಮೆಲ್ಲ ಇಷ್ಟಾರ್ಥ ನೆರವೇರಿಸಿ ಅಂತ ಎಲ್ಲರೂ ಭಕ್ತಿಯಿಂದ ಪ್ರಾರ್ಥನೆ ಮಾಡಿಕೊಂಡು ಕುಂಭುಮಾಂಚನ ಶುರು ಮಾಡಿ ಶ್ರೀ ಪಾರ್ವತಿ ಪರಮೇಶ್ವರಿ ಓಂ ದೇವ್ಯಾ ದೇವ್ಯೇ ನಮೋ ನಮಃ ಓಂ श्रियाय नमः ओ नमः ओ भारत्ये नमः ओम भद्राये नमः ओम सर्वाण्ये नमः ओम विजयाये नमः ओम जयाय नमः ओम वाण्ये नमः ओम महागौर नमः ओम सर्वागताय नमः ओम वाराये नमः ओम कमलप्रियाये नमः ओम महासरस्वत्ये नमः ओम कमलाये नमः ओम भायाय नमः ओम आतंगाय नमः ओम अपराय नमः ओम अचा नमः ओम शाकंबर्य नमः ओम शिवाये नमः ओम चंद्रय नमः ॐ कुण्डल्ये नमः ॐ वैष्णव्ये नमः ॐ क्रियाय नमः ॐ श्रियाय नमः ॐ इन्द्राय नमः ॐ मधुमत्ये नमः ॐ गिरिजाय नमः ॐ सुभगाय नमः ॐ अम्बिकायै नमः ॐ ताराय नमः ॐ पद्मावत्यै नमः ॐ हंसाय नमः ॐ पद्मनाभस्सहोदर्ये नमः ॐ अपर्णाय नमः ॐ ललिताम्बिकाय नमः ॐ दात्रे नमः ॐ कुमार्ये नमः ॐ श्रीवाहिन्ये नमः ॐ शाम्बक् त्याय नमः ॐ विश्वारूपिण्ये नमः ओम् आर्याय नमः ओम् ऋणान्ये नमः ॐकार्ये नमः ॐ क्रोधिन्ये नमः ॐ सुधिनाय नमः ओम् अचलाय नमः ॐ सूक्ष्माय नमः ॐ परात्पराय नमः ओम शोभाये नमः ओं सर्वर्णा नमः ओम प्रिया नमः ओम महालक्ष्मी नम धाए नम ओं स्वादाए नम ओम स्वाहाये ओम ओं नमः ओम लोकमाध्याय नमः ओम त्रिपुराये नमः ओम त्रिपाधा नमः ओम दुर्गाये नमः ओम ग्राम्ये नमः ओं पुष्कराये नमः ओं पुष्क

ॐ कामदाय नमः ॐ कलहंसिन्ये नमः ॐ सलज्जाये नमः ॐ कुलज्जाये नमः ॐ प्राज्ञाये नमः ॐ प्रभाय नमः ॐ मदनासुन्दर्ये नमः ॐ वागेश्वर्ये नमः ॐ विशालाख्याय नमः ॐ सुमङ्गल्यै नमः ॐ महाकाल्ये नमः ॐ माहेश्वर्ये नमः ॐ भैरव्ये नमः ॐ चज्ञाय नमः ॐ भुवनेश्वर्ये नमः ॐ नित्याय नमः ओम सानंदे बाबा ये नमः ॐ सत्य ज्ञाना ये नमः ॐ तमोपाये नमः महेश्वर अप्रियंकर ये नमः महादिप्रसंदर्ये नमः दुर्गा परामिश्वरी नमः अम्बिका परामिश्वरी नमः चंडिका परामिश्वरी नमः राजा राजेश्वरी नमः श्री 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 पार्वती परमेश्वरे देव्ये नमो नमः ॐ सर्वमङ्गलाभागल्ये शिवे सर्वार्थसाधिके शरण्ये त्रयम्बे गौरि नारायणे नमोऽस्तु सर्वमङ्गलाभाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्रयम्ब ए नारायणे नमोऽस्तु सर्वमङ्गल शिवे सर्वार्थसाधिके शरण्ये प्रलम्बके गौरी नारायणी नमोस्तुते ॐ श्री महालक्ष्मी नम नमः काली नमः पारते परमेश्वरि देव्यै नमो नमः नमादिव्या अष्टोत्तर कुकुमार्चनं समर्पयामि स्वाहा ॐ प्राणय स्वाहा स्वाहाय स्वाहा ज्ञानाय स्वाहा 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 ब्रह्मणे स्वाहा

श्री गणवन्दे ॐ श्री श्रीमहालक्ष्मी महासरस्वती महागालिवोपराक चतुर्वेदाप्रिय चतुर्वेद सेव मम धारय ॐ अग्निमेल पुराहीतम् यज्ञस्य देवमृत्तिजम् अवतारम् हरि ओम् सविता प्रयत श्रेष्ठतमाय कर्मणे ಹರಿ ಇ ಓಂ ಅಗ್ನಾಯ ಧೃಣಾನೆ ನಿ ಹರಿಷ್ಟಯೋಂತ ವೇತಯೇ ಶಯಾ ರವಿಷ್ಟವಂತುನಾ ಹರಿ ಓಂ ಪರ್ವ ಪರ್ವಕಾಲದಲ್ಲಿ ಅಮ್ಮನವರಿಗೆ ವಿಶೇಷವಾಗಿ ಸೇವೆ ನಡೀತಾ ಇದೆ ಅವೆಲ್ಲರೂ ಭಕ್ತಿಯಿಂದ ಪ್ರಾರ್ಥನೆ ಮಾಡಿಕೊಳ್ಳಿ लक्ष्मी महासरस्वती महाकाल्ये नमो नमः ॐ कर्पूरगौरम् करुणावतारम् संसारसारम् सदा वसन्त हृदयारविन्दे भवं भवानी सहितं नमामि भवं भवानी सहितम् नमामि भव स इत नमामि ओम् यदा यथा हि धर्मस्य ग्लानिर्भवते भारत अभ्यस्ता अधर्मस्य तदात्मानम् सृजाम्यहम् परित्राणाय साधूनाम् विनाशाय धर्मसंस्थापनर्थाय संभवामि युगे युगे हर नम पार्वती पतये हर हर भरत माता की भरत माता की भरत माता की हर न पार्वती पतये हर हर महा

र्पणमस्तु श्री नमो श्रीमहापाती वेदोत्तम देवदोक्रमहामङ्गला नीराज सद्दर्शयामि नीराजनानन्तरम् आचमनं समर्पयामि आचमनानन्तरं हरिमलभत्रपुष्पाणि समर्पयामि रक्षान् धारयामि नमस्करोमि नमस्करोमि ॐ श्रद्धामेधामृग् विद्यामृद्युमहामारुद्यं देहि मे परादा पराधसहस्राणि क्रियन्ते मा दासोहत्वा क्षमस्वा परमेश्वर